हे विश्वं तर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदितं प्राणिविकल्पं पुनः माया कल्पित देश काल कलना वैचित्र्य चित्रीकृतं मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। आयसैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्यः साक्षात्करणात् भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। नानाचित्रखटोदर स्थित महादीप प्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरण द्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्ये तत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमास्व हमिति भ्रान्ताभृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोह संहारिणे तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। दिवाकरेन्दु सदृशो माया समाच्छादना सन्मात्रकरणोपसंहरतो यो भूत्सु सुप्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। काल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्याववृत्तास्वनुवर्तमानमहमित्यन्तः सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्यचार्यतया तथैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जाग्रति वा एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। ूरम्भामो निलोम्बरं महर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्मात् विभो तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। ूरम्भांस्य नलो हिलोम्बर अहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्मात् विभो
तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये धर्मात्मत्वमिति सुपुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनाश्वश्रवणात् तदर्थमननात् ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वं महाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सर्वात्मत्वमिति सुपुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनाश्वश्रवणात् तदर्थमननात् ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वं महाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् नो निरोम्बर अहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये भांस्यनलो निलोम्बर अहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परस्मात् विभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्मात् परस्मात् विभो